तैलाभिषकम् च करिष्ये तदङ्गकलशाराधनञ्च कर्ष्ये कलशे गन्धपुष्पाक्ष्मे भवत्पर्यमा षण् इन्द्रो बृहस्पतिः षण् विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते नमस्तेवायो त्वमेव प्रत्यक्षम् ब्रह्मासि त्वामेव प्रत्यक्षम् ब्रह्म वदिष्यामि ऋतम् वदिष्यामि सत्यं वदिष्यामि तन्मामवतु तद्वक्तारमवतु अवतु माम् भवतु वक्तारम् ओम् शान्ति शान्तिः शान्ति शीक्षाम् या आख्यास्यामः वर्णस्वरः मात्राबलम् सामसन्तानः इत्युक्तः शी ईक्षाध्यायः सह नो यशः सह नो ब्रह्म यथामासा अहर्जरम् एवम् माम् ब्रह्मचारिणः धातरायन्तु सर्वदस्वाहा प्रतिवेशोऽसि प्रमा भाहि प्रमापद्यस्व भूर्भुवःसु वरिदि वा एतास्तिस्रो व्याहृदयः तासा मुहस्मैकाञ्च दुःखीम् महाजमस्यः प्रवेदयदे मह इति तद्ब्रह्म स आत्मा अङ्गान्य्या देवताः भूरिदि वा अयम् लोकः भुव शन्न इन्द्रो बृहस्पतिः षण्णो विष्णुरुक्रमः नमो ब्रह्मणे नमस्तेवायो त्वमेव प्रत्यक्षम् ब्रह्मासि त्वामेव प्रत्यक्षम् ब्रह्म वदिष्यामि ऋतम् वदिष्यामि सत्यम् वदिष्यामि तन्मामवतु तद्वक्तारमवतु अवतु माम् अवतु वक्तारम् ओ शान्ति शान्तिः शीक्षाम् या आख्यास्यामः वर्णस्वरः मात्राबलम् सामसन्तानः इत्युक्तशी ईक्षाध्यायः सह नो यशः सह नो ब्रह्मरण्मयः अन्तरेण तालुके न एषस्तव इवावलम्बते स एन्द्रयोनिः यत्रासोकेशान्तोऽपि वर्तते यवोह्यशीर्षकपाले भूरित्यग्नौ प्रतितिष्ठति भव इति वायौ सुवरित्यादित्ये मह इति ब्रह्मणि आप्नोतिस्वाराज्यम् आप्नोति मनदस्पतिम् वाक्पदिश्चक्षुष्पतिः श्रोत्रपदिर्विज्ञानपदिः एतत्ततो भवति आकाशशरीरम् ब्रह्म सत्यात्मप्राणारामम् मन आनन्दम् शान्तिसमृद्धमृतम् इति प्राचीनयोग्यो दम्रत अधाधिप्रजम् अथाधिप्रजम् मादापूर्वरूपम् पितोत्तररूपम् प्रजासन्धिः प्रजननगुंसन्धानम् इत्यधिप्रजम् अधाध्यात्मम् अधराहनुः पूर्वरूपम् उत्तराहनुरुत्तररूपम् वाक्सन्धिः जिह्वासन्धानम् इत्यध्यात्मम् इतीमा महासुगुंहिताः य एवमेदा महासुगुंहिता व्याख्याता वेदा सन्धीयते प्रजया पशुभिः ब्रह्मवर्चसेनान्नाद्येन सुवर्गेण लोकेन यच्छन्दसा मृषभो विश्वरूपः छन्दोभ्योऽध्यमृता को आत्मनः कोषोऽसि मेधयापि हितः सुतं मे गोपाया आवहन्ति वितन्वाना कुर्वानाचीरमात्मनः वासागुंसिमगावश्च अन्नपाने च सर्वदा ततो मे श्रियमावह लोमशाम्बशुभिः सह स्वाहा आमायन्दु ब्रह्मजारिण स्वाहा पिमा यन्दु ब्रह्मजारिण स्वाहा प्रमायन्दु ब्रह्मजारिण स्वाहा दमायन्दु ब्रह्मजारिण स्वाहा शमायन्दु ब्रह्मजारिण स्वाहामधिद्यौ दिशमधिविद्यमधिप्रजमध्यात्मम् तामहासगुम्भिता अधाधिलोकम् पृथिवीपूर्वरूपम् ज्यौरुत्तररूपम् आकाशसन्धिः सन्धिः वायुःसन्धानम् इत्यधिलोकम् अधाधिज्योतिषम् अग्निः पूर्वरूपम् आदित्यवुत्तररूपम् आपःसन्धिः वैद्युतःसन्धानम् इत्यधिज्योतिषम् अधाधिविद्यम् आचार्यः पूः इति वायुः सुवरित्यादित्यः मह इति चन्द्रमाः चन्द्रमसावापसर्वाणि ज्योतिगुंषि महीयन्ते भूर्दिवारिचः भुव इति सामानि सुवरिदियजुगुञ्झि मह इति ब्रह्म ब्रह्मणा सर्वे वेदा महीयन्ते भूरिदिवै प्राणः भुव इत्यबाणः सुवरिदिव्यानः मह इत्यन्नम्